आरभामहे। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म जन्न बन्धाय साविद्याय विमुक्तये आयासाय परं कर्म विद्यान्याशिल्पनैपुणम्। दृश्य अनुवर्तते। श्री गुरुभ्यो नमः। प्रणामः सर्वेभ्यः। नमस्कारः महोदय। ह्यः अस्माभिः किं चिन्तितम् इति चेत् यः यद्वार्तिकमस्ति अकारस्य वृतोपदेशः आकारग्रहणार्थः इति आकारग्रहणार्थम् इति यद्वार्तिकं तेन वार्तिकेन यः विवृतः आकारः वर्तते तस्य किं प्रयोजनम् इति ज्ञाप्यते इति एकं चिन्तनं कृतं ह्यः। आक्षेपः कृतः आसीत् किं संवृतस्य विवृतोपदेशः क्रियते वा उत यः विवृतः वर्तते तस्य प्रयोजनम् अनेन वार्तिकेन उच्यते वा इति आक्षेपे कृते प्रयोजनम् उच्यते इति तत्र ज्ञापकं किं सूत्रमिति उक्तम् अ इति सूत्रेण तद् ज्ञाप्यते इति चिन्तनं कृतम्। सम्यक् वा? तदुपरि पुनः आक्षेपोऽपि कृतः नास्ति अ इति सूत्रं यदस्ति तद् ज्ञापकं भवितुं नार्हति, यतः अतिखट्वः अतिमालः इत्यादिषु यः दीर्घः आकारः वर्तते तस्य स्थाने आदिश्यमानः यः ह्रस्वः आकारः तस्य संवृतविधानार्थम् अ इति सूत्रं चरितार्थं, तस्मात् तत् सूत्रं न व्यर्थम्, अतः तद् ज्ञापकमपि भवितुं नार्हति इति आक्षेपः कृतः आसीत्। तत्र प्रदीपेऽपि एकः आक्षेपः चिन्तितः। आकारः तावत् विवृतः वर्तते, अकारः संवृतः वर्तते इति कृत्वा अकारेण आकारस्य ग्रहणं न स्यात्, कथं पुनः अतिखट्वः अतिमालः इत्यादिषु ह्रस्वः आदिश्यते इति चेत् तत्रापि उदीचा मातः स्थाने एकपूर्वायाः इति सूत्रेण यदि आकारस्य ह्रस्वः अकारः न स्यात् तर्हि तेन सूत्रेण विधीयमानं यद् ईत्वं तद् व्यर्थं स्यात्, अतः व्यर्थं स ज्ञापयति यत् दीर्घस्य आकारस्य स्थाने ह्रस्वः अकारः आदिश्यते इति। एतावत् चिन्तनं ह्यः अस्माभिः कृतम्। एतावत् अवगतं खलु? आं महोदय, एका शङ्का अस्ति महोदय। हा। अत्र सामान्येन तु सूत्रं नाम अल्पाक्षरमसन्दिग्धम् इति काचित् कारिका अस्ति। तर्हि अत्र व्यर्थम् इति किमर्थं कदापि न आगच्छेत् किल? अत्र तद् व्यर्थं प्रसक्तिः नैव। कदापि न आगच्छेत् किल? तर्हि प्रश्नः किमर्थं जायमानः अस्ति? इत्युक्ते पश्यन्तु, व्यर्थम्। अस्माभिः सर्वांश इत्युक्ते सर्वथा तत् सूत्रं व्यर्थमिति न उच्यते, व्यर्थं स्यात् इति तेन सूत्रेण यः अर्थः उच्यमानः सः अर्थः यदि न स्वीक्रियेत तर्हि तस्य व्यर्थापत्तिः। अस्तु। तद् व्यर्थं सत् किमपि ज्ञापयति, किञ्चित् प्रयोजनं कथयति इति। अस्तु। तेन सूत्रेण यः अर्थः वक्तव्यः सः अर्थः इदानीं तत्र नान्वितो भवति इति कृत्वा तद् व्यर्थम्। तर्हि अस्तु अस्तु, व्यर्थं सत् किं स्पष्टम्। ज्ञापयति, किञ्चित् प्रयोजनं तु ज्ञापयति इत्यर्थः। अस्तु, स्पष्टम्। अस्तु वा? अस्तु, तर्हि एतावत् सर्वेभ्यः अपि स्पष्टम् इति भावयामि। अग्रे गच्छामि। इदानीम् आक्षेपः तर्हि कृतः वर्तते। कः आक्षेपः इत्युक्ते अ इति सूत्रं व्यर्थं सत् अकारस्य नाम विवृतः यः आकारः वर्तते तस्य प्रयोजनं ज्ञापयति इति अ इति सूत्रं तत्र ज्ञापकं भवितुं नार्हति इति आक्षेपः कृतः। एवं खलु? आम्। तत्र इदानीं समाधानं दीयते। अर्थात् अ इति सूत्रं अतिखट्वः अतिमालः इत्यत्र चरितार्थम् इति उक्तं तैः। सम्यक् वा? किमर्थम् इति चेत् तत्र यः दीर्घः आकारः वर्तते तस्य स्थाने आदिश्यमानः यः ह्रस्वः अकारः सः विवृतः आदिश्यते स्थानिनः विवृतत्वात्। अतः तस्य विवृतत्वात् तस्य संवृतविधानार्थम् अ इति सूत्रम् अपेक्षितम् इति तैः उक्तम्। अतः तत्र इदानीं समाधानं दीयते। पठन्ति वा केऽपि? नैत
नैतदस्ति तदेव किल महोदय आमां समाधान तदेव साधकभाष्यम् साधकभाष्यम् एवं नैतदस्ति नैव लोके न च वेदोकारो वेदे विवृतोऽस्ति वेदे वेदेकारो अकारः विवृतोऽस्ति हम्म, आ, कस्तर्हि संवृतः योऽस्ति स भविष्यति हम्म, तदे तदेतत् तत्प्रत्यापत्तिवचनं हम्म, तदेतत् प्रत्यापत्तिवचनं हम्म, ज्ञापकमेव भविष्यति हम्म, विवृतस्योपदिश्यमानस्य प्रयोजनमन्वाख्यायते इति एवम् इदानीं समाधानमत्र दीयमानमस्ति तैः किमुक्तम् इत्युक्ते यः दीर्घः आकारः वर्तते विवृतः तस्य स्थाने आदिश्यमानः अकारः अपि विवृतः आदिश्यते इति खलु अतः तस्य विवृतस्य अकारस्य संवृतविधानार्थम् इदं सूत्रमपेक्षितम् इति तैः उक्तम् सम्यक् वा परन्तु इदानीं सिद्धान्तिभिः किं समाधानं दीयते इत्युक्ते नास्ति तद् प्रयोजनम् अ इति सूत्रस्य भवितुं नार्हति अर्थात् तत्र आकारस्य स्थाने आदिश्यमानः यः अकारः तस्य संवृतविधानार्थम् इदं सूत्रं न अपेक्षितम् इति वदति कुतः इति चेत् यः ह्रस्वः आकारः वर्तते सः विवृतः नैव अस्ति लोके उत वेदे कुत्रापि अकारः विवृतः नैव उपलभ्यते यदि विवृतः अकारः उपलभ्यते तर्हि खलु तस्य आदेशः भवितुमर्हति आम् परन्तु विवृतः आकारः नैव अस्ति इति कृत्वा अत्र यद्यपि आकारः विवृतः तथापि तस्य स्थाने आदिश्यमानः यः ह्रस्वः आकारः सः तु संवृतः एव आदिश्यते विवृतस्य अकारस्य अभावात् सम्यक् वा तर्हि इदानीम् हम्म, आदिष्टः यः अकारः सः स्वतः एव संवृतः इति कृत्वा किं तस्य पुनः संवृतविधानार्थम् इति सूत्रं नापेक्षितं तद्व्यर्थमेव व्यर्थं सत् ज्ञापयति किमिति वार्तिकेन अकारस्य विवृतस्य अकारस्य प्रयोजनं ज्ञाप्यते इति ज्ञापयति स्पष्टमेतावत् तदेव अत्र पूर्वम् उक्तं किल महोदय अत्र प्रयोजनमेव हम्म प्रोक्तम् इति किल पूर्वं तदेव उक्तं किल पूर्वं तैः किमुक्तम् इत्युक्ते नास्ति पूर्वं प्रयोजनं न ज्ञापितम् अपि तु सूत्रस्य तत्र अन्वयः भवति इति तैः उक्तं सूत्रम् अतिखट्वः हम्म, अतिमालः इत्यत्र अन्वेति कुतः इत्युक्ते हम्म, आकारः यः दीर्घः तस्य स्थाने हम्म, आदिश्यमानः यः ह्रस्वः अकारः सः अपि विवृतः एव आदिश्यते स्थानिनः विवृतत्वात् आम् सम्यक् वा यदि अतः इदानीं अतः तैः किमुक्तं तर्हि तस्य यः अकारः विवृतः आदिष्टः तस्य संवृतविधानार्थम् इदं सूत्रम् इति सूत्रम् इति तैः उक्तम् आम् सम्यक् वा यतः अस्माभिः प्रयोगदशायां तस्य किं क्रियते संवृतत्वमेव स्वीक्रियते इति कृत्वा यदि अस्तु अकारः विवृतः तस्य संवृतविधानम् इत्यनेन सूत्रेण न क्रियेत तर्हि यः अस्माकं सिद्धान्तः प्रयोगदशायां तु संवृतः इति सः भज्येत हम्म, अतः तस्य तर्हि यः आदिष्टः ह्रस्वः आकारः तस्य संवृतविधानार्थम् इदं सूत्रम् अपेक्षितम् इति तैः पूर्वपक्षिभिः उक्तम् अतः इदानीं आम् वयं किं समाधानम् अस्माभिः दीयते इत्युक्ते नास्ति तत्र आदिश्यमानः यः ह्रस्वः अकारः सः स्वतः एव संवृतः आदिश्यते हम्म, कुतः विवृतः न भवति इत्युक्ते विवृतः आकारः नास्ति एव कुत्रापि लोके वा वेदे वा क्वापि नास्ति आम् सम्यक् वा तर्हि दीर्घस्य आकारस्य स्थाने आदिश्यमानः यः ह्रस्वः आकारः सः स्वयमेव किं संवृतः आदिश्यते इति कृत्वा पुनः इदानीं तस्य संवृतस्य इत्यनेन सूत्रेण संवृतविधानं यत् क्रियमाणं तद् व्यर्थम् आम् व्यर्थं सत् किं ज्ञापयति इति सूत्रम् इति चेत् अकारः विवृतः वर्तते परन्तु तस्य प्रयोजनम् अनेन वार्तिकेन उच्यमानं वर्तते इति ज्ञापयति अस्तु स्पष्टम् स्पष्टम् एकवारम् अहं पङ्क्तिं पठामि यदि अन्वयः न भवति तर्हि प्रष्टुं शक्यते न एतदस्ति भवद्भिः यदुक्तं तद् न कुतः नैव लोके न च वेदे अकारः विवृतः अस्ति लोके वा वेदे वा क्वापि अकारः विवृतः नास्ति
कस्तर्हि तर्हि कः आकारः वर्तते इति चेत् संवृतः यः अस्ति सः भविष्यति विद्यमानस्य एव आदेशाः भवन्ति इति एकः नियमः अस्ति तर्हि विद्यमानः कः अत्र इत्युक्ते संवृतः एव विद्यमानः इति कृत्वा सः एव आदिश्यति अत्र न तु विवृतः अस्तु वा अस्तु तदेतत् प्रत्यापत्तिवचनं ज्ञापकमेव भविष्यति तर्हि अधुना अ इति यत् सूत्रमस्ति तद् पुनः संवृतस्य संवृतविधानार्थं नापेक्षितम् अतः तद् व्यर्थं सत् ज्ञापकमेव भवति किं ज्ञापयति इति चेत् वदति अग्रे विवृतस्य उपदिश्यमानस्य प्रयोजनमन्वाख्यायते इति ज्ञापयति एतावत् स्पष्टं सर्वेभ्यः स्पष्टं महोदय अग्रे गच्छामः तर्हि प्रदीपं पठन्ति वा केऽपि नैर्तदिति नै तत्र नैर्तदिति एव किल महोदय नै न न नैतदिति रे तद् षड् संख्या स्थापिता अस्ति नैतदिति अस्तु अस्तु नैतदिति प्रयुक्तानाम् अनुशासनात् प्रयोगे प्रयोगे य विवृतस्याकारस्य प्रयोगे च चकारः अस्ति तत्र चकारः प्रयोगे प्रयोगे च विवृतस्य विवृतस्य आकारस्य अकारस्य अभावात् विवृतस्य अकारस्य विवृतस्य अकारस्य अकारस्य अभावात् अभावात् संवृत एव भविष्यति इति ज्ञापिकैव अवगतं वा इदम् अस्य अर्थः अवगतः वा स्पष्टम् स्पष्टमस्ति अत्र किमपि वक्तव्यमिति नास्ति तदेव उच्यमानमस्ति इत्युक्ते लोके उत वेदे येषां शब्दानां प्रयोगः क्रियते तेषामेव अनुशासनं क्रियते तर्हि अनुशासनात् प्रयोगे इदानीं विवृतस्य अकारस्य कुत्रापि सत्त्वं नास्ति प्रयोगे विवृतस्य अकारस्य अभावात् तस्य इदानीं प्रवृत्तिरेव नास्ति इत्यस्मात् तस्य विधिरपि भवितुं नार्हति तर्हि संवृतः वर्तते इति कृत्वा संवृतः एव विधीयते तस्मात् इति यत् प्रत्यापत्तिवचनं तद्व्यर्थमेव व्यर्थं सत् किं ज्ञापयति इत्युक्ते तदेव उपदिश्यमानस्य प्रयोजनमन्वाख्यायते इति ज्ञापयति इति प्रतिपकारेणापि तत् स्पष्टं कृतम् अत्र अग्रे प्रयोगावसरे एव उक्तं परन्तु प्रक्रियावसरे अत्र विवृतरूपम् आवश्यकम् अस्ति इति किमर्थं न उच्यते अवश्यं विवृतत्वम् अस्ति एव तस्य विवृतत्वं पूर्वमेव वर्तते तस्यैव खलु इदानीं किं प्रयोजनमिति उच्यमानं तदेव उच्यमानमस्ति अकारस्य विवृतत्वं वर्तते पूर्वमेव विवृतत्वम् उक्तम् आम् तदा अस्तु इत्युक्ते माहेश्वरसूत्रेषु यदा सः उपदिष्टः तदा अतः एव इत्यनेन सूत्रेण तदेव उच्यते विवृतमनूद्य संवृतः अनेन विधीयते इति उच्यते अतः विवृतः वर्तते सः विवृतत्वं कदा इत्युक्ते प्रक्रियादशायां केवलं किमर्थं प्रक्रियादशायां तस्य विवृतत्वं स्वीक्रियते संवृतत्वं चेत् कापि हानिः वा अत्र सावर्ण्यं न भवति किल अतः प्रक्रियानिर्वाहाय किमपेक्षितमस्ति विवृतत्वम् अवश्यम् अपेक्षितमेव अस्तु अस्तु अग्रे गच्छामः तर्हि इदं समाधानम् अवगतं खलु तर्हि इदानीम् आक्षेपः पुनः क्रियते पठन्ति वा आक्षेपभाष्यम् इति अन्या कापि पठति वा नो चेत् अहं पठामि कः पुनरत्र आक्षेपभाष्यं कः पुनरत्र विशेषः विवृतस्य उपदिश्यमानस्य प्रयोजनमन्वाख्यायेत संवृतस्य उपदिश्यमानस्य वा विवृतोपदेशश्चोद्येते इति चोद्येत इति चोद्येत इति अस्तु अत्र इदानीं पुनः पश्यन्तु आक्षेपः क्रियमाणः अस्ति कः आक्षेपः इत्युक्ते यद्वार्तिकमस्ति अकारसुवृतोपदेशः आकारग्रहणार्थः इति यद्वार्तिकं तेन वार्तिकेन विवृतस्य प्रयोजनं वा उच्यताम् अथवा तु संवृतः यः आकारः वर्तते
तस्य विवृतोपदेशः वा भवतु, तत्र विशेषः कः अस्ति? वार्तिकेन विवृतस्य प्रयोजनं वा उच्येत, अथवा तु यः संवृतः आकारः वर्तते तस्य वृतोपदेशः वा क्रियेत, तत्र कः विशेषः इति पृच्छति पूर्वपक्षी। अस्तु कः पुनरत्र विशेषः? विवृतस्य उपदिश्यमानस्य प्रयोजनमन्वाख्यायेत, संवृतस्य उपदिश्यमानस्य वा वृतोपदेशः चोद्येत। भवतु यत्किमपि कार्यं भवतु उभयोर्मध्ये, नाम तत्र कः विशेषः इति पूर्वपक्षिणा आक्षिप्यते। अवगतं? स्पष्टमस्ति? अग्रे प्रतिपदं पठन्ति वा? कः पुनरिति विवृतोपदेशः इत्यत्र कृतः इति वा कर्तव्यः इति वा वाक्यस्य वाक्यशेषाध्याहारे न कश्चिद् विशेषः इत्यर्थः। तदेव इदानीमपि उच्यमानमस्ति। एकं क्षणं। एकं क्षणं। आं महोदय। हरि ओम्। क्षम्यताम् आचार्य। वदतु मातुश्री। किमित्युक्ते मया किञ्चित् गन्तव्यमस्ति। अस्तु। आगच्छामि गन्तव्यमस्ति मया किञ्चित्। एकं कार्यं कुर्मः। अधुना अत्र कथञ्चित् इदानीं इतोपि 10 निमेषाः सन्ति। अधुना अत्र एकवारं केषाञ्चित् प्रश्नाः सन्ति चेत् पश्यामः, तस्य उत्तरं श्वः। अत्र किञ्चित् कार्यमस्ति मम, यदि श्वः आगतवन्तः सन्ति तत्र गन्तव्यम्, अतः श्वः अनुवर्तयामि। अस्तु। अत्र अद्य उक्तेषु अंशेषु केऽपि पुनरावर्तनं कर्तुम् इच्छन्ति वा एकवारं? येभ्यः अर्थावगमनं न जातं तेभ्यः सुकरं भवति। ते केऽपि वाणिश्रीमहोदया कापि अनुवादं कर्तुं शक्नुवन्ति वा इति। आचार्य, अहं लीव् भवामि। अस्तु, भवन्तु भवन्तु भवन्तु। धन्यवादः महोदय। अस्तु। ये केऽपि अनुवादं कर्तुं शक्नुवन्ति वा? अद्य किम् अभूत् इति नैतदस्ति नैव लोके, तस्मात् प्रार्थनीयं सर्वम्। इदानीं तु तादृशं अन्यथा सामर्थ्यं नास्ति महोदय। किञ्चित् चिन्ता नास्ति। अध्येयम् अनन्तरमेव वक्तुं शक्नोमि अहं तु। पूर्वतनह्यस्तनीयकक्षासु अथवा परह्यस्तनीयकक्षासु यत् चलितं तस्य विषये वक्तुं शक्नुवन्ति केऽपि? तथा विवृतस्य उपदिश्यमानस्य प्रयोजनमन्वाख्यायते, ततः अपि केऽपि इच्छन्ति चेत् अनुवादं कर्तुं शक्नुवन्ति, अन्यथा समापयामः। समापयामः इति एव उत्तमं भाति महोदय। तत् योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म यन्न बन्धाय सा विद्याया विमुक्तये आयासाय परं कर्म विद्यान्याशिल्पनैपुणम्।